सरलम् उत्तरम्। बहुप्राचीने काले कश्चन धनिकः वणिक् आसीत्। सः परमस्वार्थी कृपणः च आसीत्। एकदा सः वाणिज्यार्थं सुदूरस्थं नगरं प्रति प्रस्थितवान्। सः स्वसाहाय्यार्थं यूसुफनामकं युवकम् आत्मना सह नीतवान्। प्रस्थानात् पूर्वं यूसुफः उक्तवान्, प्रभो, प्रायः अहं सुदूरप्रयाणस्य श्रान्तिं सोढुं न शक्नुयाम् इति। तद्विषये भवतः किमर्थं चिन्ता? श्रमविभागे अहं साहाय्यं करिष्यामि इति अवदत् धनिकः। वणिक् वस्तुवाहने योजितस्य अश्वस्य उपरि उपविश्य प्रयाणं कृतवान्। अश्वेन सह धावनीयम् आसीत् यूसुफेन। एकवारम् अपि अश्वस्य उपरि उपवेष्टुं यूसुफाय अवकाशं न दत्तवान् धनिकः। यदा अश्वस्य अल्पा विश्रान्तिः तदा एव यूसुफस्यापि विश्रान्तिः। एतेन एव क्रमेण आसायं प्रयाणं प्रवृत्तम्। रात्रौ कुत्रापि पटमण्डपं निर्माय विश्रान्तिः स्वीकरणीया इति धनिकः सङ्कल्पितवान्। तदनुगुणं प्रशस्ते स्थले पटमण्डपः निर्मितः। अश्वस्य आहारक्षालनादिकव्यवस्थां करोतु इति आदिश्य धनिकः विश्रान्त्यर्थं पटमण्डपस्य अन्तः गत्वा शय्यां प्रसार्य सुप्तवान्। तदा यूसुफः वदत्, श्रमविभागे साहाय्यं क्रियते इति प्रस्थानसमये उक्तम् आसीत् भवता। अतः मध्यरात्रपर्यन्तम् अहं रक्षणव्यवस्थां निर्वक्ष्यामि। तदनन्तरं भवान् तत्कार्यं करोतु। अहं किञ्चित् विश्रान्तिं स्वीकरिष्यामि इति। वत्स, श्रमविभागस्य क्रमः अन्यरूपेण चिन्तितः मया। विक्रय्यवस्तूनाम् अश्वस्य च रक्षणं भवता एकेन एव कर्तुं न शक्येत। अतः पटमण्डपात् बहिः स्थितस्य अश्वस्य रक्षणं भवान् करोतु। अन्तः स्थितानां वस्तूनां रक्षणम् अहं करिष्यामि इति असूचयत् वणिक्। यूसुफः स्वामिनः आदेशं पालयन् पटमण्डपात् बहिः वृक्षस्य अधः उपविश्य रक्षणकार्ये अवधानं दत्तवान्। शान्तिकारणतः उपविष्टेन एव तेन अल्पा निद्रा प्राप्ता। मध्यरात्रसमये पटमण्डपस्य अन्तः शयितः धनिकः अपृच्छत्, यूसुफ, किं क्रियमाणमस्ति भवता इति। चिन्तयन्नस्मि श्रीमन्, यूसुफः उत्तरं दत्तवान्। कस्य विषये चिन्तनं? वणिक् अपृच्छत्। पाटलपुष्पस्वीकारार्थं यदा गम्यते तदा कण्टकपीडमात्रम् एव प्राप्यते चेत् किं करणीयम् इति। कण्टकपीडाम् उपायेन परिहृत्य ततः प्रत्यागन्तव्यम् मित्र। बुद्धेः उपयोगः करणीयः इति उक्त्वा पुनरपि निश्चिन्ततया निद्रां कृतवान् धनिकः। घण्टाद्वयानन्तरं सः पुनः अपृच्छत्, यूसुफ, अधुना भवता किं क्रियते इति। चिन्तनम् एव क्रियते श्रीमन्। इदानीं कीदृशं चिन्तनं प्रचलति? यदि श्वः सूर्यः एव न उदयात् तर्हि किं भवेत्? न कापि चिन्ता। अहं तु उषःकाले उत्थाय सूर्योदयस्य प्रतीक्षाम् अकृत्वा प्रयाणम् अनुवर्तयिष्यामि इति उक्त्वा वणिक् पुनरपि निद्राम् अकरोत्। पुनरपि घण्टाद्वयानन्तरं शयानः एव सः अपृच्छत्, किं क्रियते यूसुफ इति। इदानीम् अपि गाम्भीर्येण चिन्तयन् एव अस्मि श्रीमन्। इदानीन्तनचिन्तनस्य विषयः कः? अपृच्छत् धनिकः। ह्यः तु मम स्वामी अश्वस्य उपरि उपविष्टः सन् प्रयाणम् अकरोत्, अहं च अधावम्। किन्तु अद्य अश्वस्य उपरि कः उपविशेत्, कश्च धावेत् इति चिन्तयन् अस्मि। यदि अश्वः एव न भवेत् तर्हि मम स्वामी किं वा कुर्यात् इति मम चिन्तनम् इति उक्तवान् यूसुफः।
अश्वाभावे मया अपि पादाभ्यां गम्यते इति उत्तरं दत्तवान् धनिकः। किञ्चित् कालानन्तरं तस्य मनसि विचारः आगतः, यूसुफः वचनस्य विशेषतात्पर्यं किमपि अस्ति इति। अतः सः झटिति उत्थाय बहिः आगत्य परिशीलितवान्। किन्तु तत्र न आसीत् यूसुफः न वा तदीयः अश्वः। अश्वम् आरुह्य ततः पलायितवान् आसीत् यूसुफः। यदि दत्तस्य आश्वासनस्य अनुगुणं यूसुफस्य विश्रान्त्यर्थम् अपि अल्पः अवकाशः कल्पितः स्यात्, तर्हि यूसुफः अश्वस्य अपहरणं न अकरिष्यत्। मूर्खेण मया अविवेकः कृतः इति चिन्तयन् महान्तं खेदम् अनुभूतवान् धनिकः। किन्तु महता खेदेन अपि किम्? सुदूरप्रयाणं पादाभ्याम् एव करणीयम् आसीत् तेन। कथा समाप्ता।